अथ श्रीगणपत्यथर्वशीर्षं हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलविदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधार स्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मा। गणादीन् पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रिद्गायत्री छन्दः। श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनं देवं जगत्कारणमच्युतं। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलविदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि।
सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिन् पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते स्थूलम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोमा गणादिन् पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं
संहिता संधिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतं आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते स्थूलम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते स्थूलम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः।
हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मा गणादिन् पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशिरो योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोपपातकात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयते प्रातरधियानो रात्रिकृतं पापं नाशयते सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दते इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यते स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चते स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति
यो मोदकसहस्रेण यजते स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वे भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महापापात् प्रमुच्यते, महादोषात् प्रमुच्यते। स सर्वविद् भवति य एवं वेद। ॐ श्री गणपत्यथर्वशीर्षम्। अथ श्रीऋणहरगणेशस्तोत्रम्। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायोक्तं पप्रच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारगा। उपायं ऋणनाशस्य कृपया वद साम्प्रतं। श्रीशिव उवाच सम्यक् पृष्टं त्वया भद्रे लोकानां हितकाम्यया। तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। विनियोगः। ॐ अस्य श्रीऋणहरमहागणपतिस्तोत्रस्य सदाशिवऋषिः अनुष्टुप् छन्दः। श्रीऋणहरमहागणपतिर्देवता ग्लौं बीजं गः शक्तिः गों कीलकं मम ऋणनाशने जपे विनियोगः। करन्यासः। ॐ गणेश अङ्गुष्ठाभ्यां नमः। ऋणं छिन्धि तर्जनीभ्यां नमः। वरेण्यं मध्यमाभ्यां नमः। हुं अनामिकाभ्यां नमः। नमः कनिष्ठिकाभ्यां नमः। फट् करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ गणेश हृदयाय नमः। ऋणं छिन्धि शिरसे स्वाहा। वरेण्यं शिखायै वषट। हुं कवचाय हुं नमः। नेत्रत्रयाय वौषट। फट् अस्त्राय फट्। ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निवेष्टं ब्रह्मादिदेवः परिसेव्यमानं सिद्धर्युतं तं प्रणमामि देवं। श्रीगणेशाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन् नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। मन्त्रो यथा ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः फट। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः
एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तना सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्मावर्तना सम्यक् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन् नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशऋणं छिन्धे वरेण्यं हुं नमः फट इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तना सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्मावर्तना सम्यक् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन् नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशऋणं छिन्धे
वरेण्यं हुं नमः फट इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21संख्याभिः पुरश्चरणमीरितं सहस्रावर्तना सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्मावर्तना सम्यक् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फडन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशऋणं छिन्धे वरेण्यं हुं नमः फट इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21संख्याभिः पुरश्चरणमीरितं सहस्रावर्तना सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्मावर्तना सम्यक् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फडन्तोऽयं महामन्त्रः
सार्धपञ्चदशाक्षरः। मन्त्रो यथा ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 पुरश्चरणमीरितं सहस्रावर्तना सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्मावर्तना सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। श्रीकृष्णयामलतन्त्रान्तर्गतं ऋणहरगणपतिस्तोत्रम्। अथ श्रीहरिद्रागणेशकवचम्। ईश्वर उवाच शृण्वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ मामोदश्च शिरः पातो प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातो भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः। गणक्रीडान्वितः पातो वदने सर्वसिद्धये। जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदयं पातो विघ्ननाथश्च वक्षसि। गणानां नायकः पातो बाहुयुग्मं सदा मम। विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातो गुह्यदेशे ममारुणः। व्यालयज्ञोपवीते मां पातु पादयुगे सदा। जापकः सर्वदा पातो जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः। य इदं प्रपठेन्नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायान्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात्। ईश्वर उवाच शृण्वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ मामोदश्च शिरः पातो प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातो भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः। गणक्रीडान्वितः पातो वदने सर्वसिद्धये। जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदयं पातो विघ्ननाथश्च वक्षसि। गणानां नायकः पातो बाहुयुग्मं सदा मम। विघ्नकर्ता च ह्युदरे
विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठेन्नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायान्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ मामोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदयं पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठेन्नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायान्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ मामोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो
भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदयं पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायान्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ मामोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदयं पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायान्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात्
ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ मामोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदयं पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायान्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ मामोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदयं पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं
सर्वशत्रुशयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायान्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ मामोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदयं पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठेन्नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायान्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ मामोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदयं पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा
जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठेन्नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायान्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुर्व्ययतामियात् श्रीविश्वसारतन्त्रे हरिद्रागणेशकवचं श्रीगणेशार्पणमस्तु।